मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। अग्रिमं सूत्रं धातोस्तन्निमित्तस्यैव इत्यस्ति सूत्रम्। धातोस्तन्निमित्तस्यैव त्रिपदात्मकं सूत्रं। धातोः तन्निमित्तस्य एव इति त्रिपदात्मकं सूत्रं वर्तते। अत्र अस्मिन् सूत्रे पूर्वसूत्रात् अर्थात् वान्तोयि प्रत्यये इति सूत्रं सर्वमपि अनुवृत्तं वर्तते। अत्र अनुवृत्तिः भवति सर्वमपि वान्तः इ प्रत्यये इत्यादि सर्वमपि। एवमेव येचो यवायावः इति सूत्रेण येचः इत्यप्यनुवर्तते। अत्र वान्तः आदेशः इत्युक्तत्वात् यद्यपि येचः इत्यनुवर्तते तथापि वान्तः आदेशः नाम येचो यवायावः इति सूत्रे वकारान्त आदेशः कः भवति? औ एवं आव् इत्युभावप्य वान्तादेशौ भवतः। अतः अव आव् इति उभावपि आदेशौ कयोः भवतः? ओकारस्य औकारस्य भवतः। अतः येचः इत्यस्य अनुवृत्तावपि अत्र वान्तादेशः इत्युक्तत्वात् तत्सामर्थ्यात् ओदौतोः इति लभ्यते। पूर्वसूत्रेपि तथैव वान्तोयि इत्यत्रापि तथा च ओदौतोः औ आव् एतौ स्तः इति। अत्रापि इ इति वर्तते। वान्तोयि प्रत्यये इत्यत्र इ वर्तते। प्रत्यये इत्यस्य विशेषणं भवति यस्मिन् विधिस्तदादावल्ग्रहणे यत्र अल्ग्रहणं सप्तम्यन्ततया निर्देश्य सप्तम्यन्ततया अल्ग्रहणं निर्देशनं कृत्वा विशेषणं क्रियते चेत् तत्र आदौ इति वक्तव्यं। तथा च यकारादौ प्रत्यये परे इति। अत्र धातोः इति सूत्रे वर्तते। तथा च धातोः येचः इत्युक्ते ओदौतोः इत्येव अर्थः तस्य। धातोः येचः वान्तादेशः तर्हि तन्निमित्तस्यैव इति। तन्निमित्तस्यैव इति सूत्रे एव वर्तते। तर्हि तन्निमित्तस्यैव इति सूत्रार्थः सम्पद्यते। अत्र पूर्वसूत्रे तावत् वान्तोयि प्रत्यये इति सूत्रे यद्यपि वान्तादेशः कस्य उक्तवन्तः? ओदौतोः अर्थात् येचः स्थाने वान्तादेशः कदा? यकारादौ प्रत्यये परे इत्युक्तवन्तः। अत्रापि किमुच्यते? यादौ प्रत्यये परे धातोः येचः वान्तादेशः इति। अत्र धातोः येचः धातोः येज्वर्णस्य इति विशिष्य उच्यते। पूर्वसूत्रे धातोः अवयवस्य येचः वा अथवा धातु अनवयवस्यापि येचः वान्तादेशः भवति इति पूर्वसूत्रेण उक्तं वर्तते। एवं खलु? तथा च पूर्वसूत्रेणापि सिद्धं वर्तते। पूर्वसूत्रेण यकारादौ प्रत्यये परे वान्तादेशः इति तत्र धात्ववयवस्य वा येचः अथवा धात्वनवयवस्य वा येचः वान्तादेशः भवति इत्युक्तम्। अत्र तु विशिष्य किमुच्यते? यादौ प्रत्यये परे धातोः येचः अर्थात् अवयवभूतस्य येचः वान्तादेशः इत्युच्यते। को व्यत्यासः? उभयं पूर्वसूत्रेणैव सिद्धं वर्तते। अत्र केवलं धातोः इत्युक्तवन्तः। पूर्वसूत्रेणापि धातोः अपि भवति अधातोः अपि भवति। तथा च पूर्वसूत्रेणैव वान्तादेशः सिद्धः इति कृत्वा इदं सूत्रं व्यर्थं खलु
इति प्रश्ने तत्र वक्ति कश्चन नियमः वर्तते व्याकरणशास्त्रे सिद्धे सत्यारभ्यमाणः विधिः नियमार्थम् इति। सिद्धे सत्यारभ्यमाणः विधिः नियमार्थम् अर्थात पूर्वसूत्रेणैव यद्यपि वान्तादेशः सिद्धः अथापि अनेन सूत्रेण पुनः विधीयते चेत् कुतः इत्युक्ते नियमार्थम् इति। कश्चन नियमः सम्पद्यते इत्यभिप्रायः। कः सः नियमः इति चेत् अयमेव नियमः यादौ प्रत्यये परे धातोः येचः वान्तादेशः चेत् तर्हि तन्निमित्तस्यैव इति नियमः। तन्निमित्तस्यैव इति अर्थात् धातोः येचः वान्तादेशः भवति चेत् तन्निमित्तस्यैव। तन्निमित्तस्यैव इत्यस्य तन्निमित्तस्य इति विग्रहवाक्यं कथमिति चेत् सः निमित्तः यस्य तन्निमित्तः तस्य तन्निमित्तस्य इति। सः निमित्तः इति यद्वर्तते तत्र सः इति वर्तते खलु, तच्छब्दः वर्तते सः शब्दः सर्वनामशब्दः। सर्वनाम्नां पूर्वप्रसक्तप्रधानपरामर्शित्वादित्युक्तत्वात् अत्र सः युक्त्युक्ते यादिप्रत्ययः परामर्श्यते। यादिप्रत्ययः तन्निमित्तस्य इत्युक्ते यादिप्रत्ययनिमित्तस्य इति उच्यते। यादिप्रत्ययनिमित्तस्य कस्य? ओकारस्य औकारस्य, एचः इत्यर्थः। ओकारस्य औकारस्य। तथा च इदानीं नियमः सम्पन्नः वर्तते। धातोः एचः वान्तादेशश्चेत् तर्हि तन्निमित्तस्यैव इति। अत्र एकम् उदाहरणं दास्यामि, तदा स्पष्टीभविष्यति। उदाहरणं वर्तते अत्र लव्यम् इत्यस्ति। लव्यम् इति लव्यम् इत्यत्र पश्यतु, लूञ्छेदने इति कश्चन धातुः। लूञ्छेदने इति लूञ्छेदने इत्यत्र लूञ् इत्यत्र चचजञ् तालव्यञकारः वर्तते, तस्य लोपः भवति। अनन्तरं लू इत्यवस्थायाम् अत्र अचो यत् इति सूत्रं वर्तते। अचो यत् इति सूत्रेण कश्चन यत् इति प्रत्ययः भवति। यत् प्रत्यये तावत् तकारस्य अनुबन्धेन लोपः भवति। तथा च तत्र किं भवति? केवलं य इति तिष्ठति। लू या इत्यवस्थायाम् अत्र लू इत्यत्र विद्यमान ऊकारस्य किं भवति? सार्वधातुक आर्धधातुकयोः इति सूत्रेण गुणः भवति। तथा च लू इत्यत्र विद्यमान ऊकारस्य गुणः नाम कः भवति? ऊकारस्य गुणः नाम गुणाक्षराणि भवन्ति। अकारः, एकारः, ओकारः। कः वर्णः आदेशः भवति अत्र? ओकारः। कुतः? ऊकारस्य स्थानं वर्तते ओष्ठस्थानं। तथा च ओकारस्य दन्तोष्टं न ओदौतोः कण्ठोष्टं वर्तते। अतः ओष्ठस्थानसाम्यात् तत्र किं भवति? ओकारः भवति आदेशः। तथा च कदा आदेशः भवति इत्युक्ते सार्वधातुक आर्धधातुकयोः अनेन सूत्रेण परे यदि यकार प्रत्ययः भवति तदा एव पूर्वस्थ ऊकारस्य गुणः भवति। तथा च यकारादिप्रत्ययं निमित्तीकृत्य आगतः अयम् आदेशः। सत्यं खलु? यकारादिप्रत्ययः यदा भवति तदा आगतः आदेशः वर्तते। तथा च तादृश आदेशभूतस्य ओकारस्य अवादेशः भवति चेत् तन्निमित्तस्यैव, अर्थात् तन्निमित्तस्यैव नाम यकारादिप्रत्ययनिमित्तस्यैव ओकारस्य भवति इति। तथा च यकारादिप्रत्ययनिमित्तः ओकारः वर्तते। अतः अत्र अवादेशः आगत्य
लव्यम् इति रूपं सिद्ध्यति इत्यभिप्रायः। लव्यम् इति रूपम्। एवमेव अवश्यलाव्यम् इत्यस्ति। अवश्य इति उपपदम् इति स्वीकरोतु। तदा लूञ्छेदने इति धातुः। तत्र अवश्यलाव्यम् तत्र किं भवति इत्युक्ते अत्र यद्यपि लूञ् धातोः ओरावश्यके इति सूत्रेण ण्यत्तिति प्रत्ययः आगच्छति। ण्यत् नाम मूर्धन्यणकारः प्रथमः वर्तते, अनन्तरं यकारः तकारः, तथा च ण्यत्तिति प्रत्ययः भवति। ण्यत् प्रत्यये सति तत्र ण मूर्धन्यणकारस्य अनुबन्धेन लोपः भवति। तथा च या इति शिष्यते। या इत्यवस्थायां तत्र किं भवति, लू इत्यत्र विद्यमान ऊकारस्य ण्यत् प्रत्यये परे विद्यते इति कृत्वा यकारादिप्रत्ययः विद्यते। अतः किं भवति तत्र अचोङ्निनिति इति सूत्रम्। अचोङ्निनिति इति सूत्रेण वृद्धिः भवति। वृद्धिः ऊकारस्य वृद्धिः नाम वृद्धि अक्षराणि भवन्ति आकारः ऐकारः औकारश्च। तत्र वृद्धिः नाम कः भवति, औकारः स्थानसाम्यात्। तथा च स्थानसाम्यात् औकारः आगच्छति चेत् अवश्य लौ इति भवति। लौ इत्यवस्थायां या इत्यवस्थायां तत्र किं भवति, अनेन सूत्रेण आवादेशः भवति। आवादेशे सति किं भवति, अवश्यलाव्यम् इति रूपं सिद्ध्यति इत्यभिप्रायः। अत्र तन्निमित्तस्यैव इति नियमः कृतः वर्तते। तन्निमित्तस्यैव इति कुतः तादृशनियमः, तन्निमित्तस्यैव इति किम् इति प्रश्नं पृच्छति सः। तन्निमित्तस्यैव इति नियमः किमर्थं कृतवन्तः इति चेत्, यदि तन्निमित्तस्यैव इति यदि नियमं न कुर्मः तर्हि सूत्रार्थः एवं स्यात्, किमिति, यादौ प्रत्यये परे धातोः एचः वान्तादेशः इत्येव सूत्रार्थः स्यात्। धातोः एचः वान्तादेशः तन्निमित्तस्यैव इति न भवति। तदा धातोः एचः वान्तादेशः इति। तर्हि किं सूत्रार्थ, इदानीं कः सूत्रार्थः सम्पन्नः, यादौ प्रत्यय यकारादौ प्रत्यये परे धातोः एचः, अर्थात् धातोः एचः नाम धात्ववयवभूतस्य एचः वान्तादेशः इति सूत्रार्थः। एवं सति इदानीं कश्चन किञ्चित् रूपं वर्तते, ओयते इति। ओयते इति रूपं कथं भवति इत्युक्ते, तत्र वेञ्युतन्तुसन्ताने इत्यस्ति धातुः। वेञ्युतन्तुसन्ताने इति धातोः लट्लकारे ऊयते इति रूपं भवति। तत्र वकारस्य सम्प्रसारणम् इत्यादिकम् आगत्य वचिस्वपि इत्यादि सूत्रेण सम्प्रसारणम् आगच्छति। तन्मास्तु ऊयते इत्येव स्वीकरोतु। ऊयते इति रूपं भवति। ऊयते इत्यवस्थायाम् आङ् इति कश्चन उपसर्गः आगच्छति। सः उपसर्गस्य योगे आ उ अनयोः आद्गुणः इति सूत्रेण गुणः आगच्छति। तथा च ओयते इति तत्र रूपं सिद्ध्यति। अत्र वेञ्युधातोः कर्मणि लट्लकारे एवं रूपं भवति, ओयते इति। ऊयते आङ् उपसर्गे सति ओयते इति रूपं भवति। तत्र ओयते इत्यत्र मध्ये तावत् यकारः श्रूयते। सः यकारः कः इत्युक्ते, यक् इति प्रत्ययः विद्यते कश्चन, यक् प्रत्ययः। यक् इति प्रत्ययः सः यकारादिप्रत्ययः वर्तते। इदानीं सूत्रार्थः कः सम्पन्नः, यकारादौ प्रत्यये परे धातोः एचः वान्तादेशः इति। अत्र यकारादिप्रत्ययः वर्तते। तथा च धातोः एचः नाम धात्ववयवभूतस्य एचः नाम ओयते इत्यत्र धात्ववयवभूतः एज्वर्णः एव वर्तते। तथा च धात्ववयवभूत ओकारः वर्तते इति कृत्वा तस्यापि अवादेशः स्यात्।
परन्तु तत्र अवादेशः न इष्यते अस्माभिः, न इच्छामः। अतः तत्र अवादेशस्य निवृत्त्यर्थं तन्निमित्तस्यैव इत्युक्तं। परन्तु तत्र ओकारः यः वर्तते सः ओकारः आङ् इति उपसर्गेण गुणः आगत्य ओयते इति सिद्धं। परन्तु यकाररूपप्रत्ययं निमित्तीकृत्य तत्र आगतः वा ओकारः? न आगतः। यकारादिप्रत्यये सति यकारप्रत्ययं निमित्तीकृत्य नागतं वर्तते, किन्तु गुणेन आगतं वर्तते। अतः तन्निमित्तस्यैव इति नियमात् तत्र किं न भवति, वान्तादेशः न भवति। एवमेव अपरमपि उदाहरणं भवति, औयता इति। औयता इति औयता औयता इति औयता इति रूपं। औयता इत्यत्र कथमिति चेत्, औयता इति तत्रापि एवमेव लङ्लकारः, तत्र लङ्लकारः, लङ्लकारे सति किं भवति, ऊयत इति रूपं भवति। ऊयत इत्यस्य अजादित्वात् आडजादीनाम् इति सूत्रेण आट् भवति। आट् इति आगमे सति आटश्च इति सूत्रेण वृद्धिः भवति। आ एवं उ इत्यनयोः वृद्धिः नाम औकारः भवति। औकारे सति तथा च औव्यता इति रूपं सिद्ध्यति। तत्रापि औकारः आडजादीनाम् इति सूत्रेण आकारस्य एवं ऊकारस्य च वृद्धिः आगतः। सः वृद्धिः औकारः न यादिप्रत्ययनिमित्तकः। तत्रापि यकारादिप्रत्ययः वर्तते, यक् प्रत्ययः। तत्रापि किं स्यात्, अनेन सूत्रेण वान्तादेशः अर्थात् आव् आदेशः स्यादित्यापत्तिः स्यात्। तन्निवृत्त्यर्थं किं कृतवन्तः, तन्निमित्तस्यैव इति नियमं कृतवन्तः। यदा नियमः भवति तदा किं भवति सूत्रार्थः, यादौ प्रत्यये परे धातोः एचः वान्तादेशश्चेत् तर्हि तन्निमित्तस्यैव। तन्निमित्तस्यैव नाम यकारादिप्रत्ययनिमित्तस्यैव धात्ववयवस्य एचः भवति इति। तथा च अत्र ओयते इत्यत्र औयत इत्यत्र तन्निमित्तस्य इत्युक्तत्वात् निमित्तकस्य औकारस्य ओकारस्य भवति। परन्तु अत्र ओयते इत्यत्र यकारादिनिमित्तकत्वं तस्य नास्ति ओकारस्य, एवं औकारस्यापि। अतः तत्र न भवति, अर्थात् न भवति इत्युक्ते अत्र वान्तादेशः न भवति इत्यभिप्रायः। एवं भोः, तर्हि तन्निमित्तस्य इत्येव अलम्। तन्निमित्तस्य नाम एवम् अर्थः भवति। इदानीं यादौ प्रत्यये परे धातोः एचः वान्तादेशः तर्हि तन्निमित्तस्य इति सूत्रार्थः भवति चेत् अलम्। एवकारस्य ग्रहणं किमर्थं कृतवन्तः? एव इति किमर्थं? तन्निमित्तस्य इत्युक्तत्वादेव नियमः सम्पद्यते। तन्निमित्तस्य ओयते औयत इत्यत्र न भवति इति अस्माभिः ज्ञायते। तथा च एव इति एवकारस्य पुनः किमर्थं तस्य ग्रहणं कृतवन्तः? तन्निमित्तस्य इति उक्तत्वादेव नियमः सम्पद्यते। तथा च तादृशनियमे सति ओयत औयत इत्यादिषु वारणं शक्यते, तत्र अवादेशस्य वान्तादेशस्य वारणं शक्यते। तथा च किमर्थम् एवकारस्य ग्रहणं कृतवन्तः इति चेत्, यदि एवकारस्य ग्रहणं न कुर्मः, एवकारस्य ग्रहणं, तर्हि नियमः एवमपि, अर्थात् एवकारस्य अभावे तावत् विपरीतनियमः अपि सम्पद्येत। विपरीतनियमः अपि कथमिति चेत् एवमपि वक्तुं शक्यते, यादिप्रत्ययनिमित्तस्य चेत् एचः वान्तादेशः तर्हि धातोः एव इत्यपि वक्तुं शक्यते। धातोः एचः एव इत्यपि, अर्थात् पुनरेकवारं वदामि, यादिप्रत्ययनिमित्तस्य चेत् एचः वान्तादेशः
तर्हि धातोः एचः एव धातोः एव इत्यपि वक्तुं शक्यते। तथा च एवं सति किं स्यात् बाब्रव्यः इति रूपं न सिद्ध्यति। बाब्रव्यः इत्यत्र कथं रूपं सिद्ध्यति? बभ्रु इति शब्दः। बभ्रु इति शब्दस्य बभ्रोः अपत्यं पुमान् इत्यर्थे मधुबभ्रोर्ब्राह्मणकौशिकयोः इति सूत्रं वर्तते। मधुबभ्रोर्ब्राह्मणकौशिकयोः इति सूत्रेण यञ् इति प्रत्ययः चजन्य यञ् इति प्रत्ययः भवति। यञ् प्रत्यये सति बभ्रू य इत्यवस्थायां तत्र ओर्गुणः इति सूत्रेण गुणः भवति। बभ्रू इत्यत्र विद्यमान उकारस्य ओर्गुणः इति सूत्रेण गुणः भवति। गुणे सति किं भवति? तत्र गुणे सति अर्थात् यकारादिप्रत्यये परे एव गुणः भवति। तदा गुणे सति बभ्रो इति भवति। बभ्रो इति अवस्थायां तत्र अवादेशः आगत्य बाब्रव्या इति आदिवृद्धिः अन्यसूत्रेण भवति। तथा च तत्र बाब्रव्या इति रूपं सिद्ध्यति। परन्तु एतादृशरूपं न सिद्ध्येत्। कुतः इत्युक्ते अत्र इदानीं भवद्भिः किमुक्तं वर्तते? यादिप्रत्ययनिमित्तस्य चेत् एचः वान्तादेशः तर्हि धातोः एव इत्युक्तत्वात् धातोः एव वान्तादेशः भवति। परन्तु बभ्रू इत्यत्र विद्यमान ओकारः न धातु अवयवः वर्तते, धात्व किन्तु शब्दः वर्तते। तथा च धात्ववयवभूतस्य एव एचः वान्तादेशः इति यदि भवद्भिः नियमः क्रियते, विपरीतनियमः क्रियते, तदा तत्र न स्यात् वान्तादेशः इत्यभिप्रायः भवति। अतः एवकारस्य ग्रहणं कृतं वर्तते। इदानीम् एवकारस्य ग्रहणे कृते सति अस्माकं यदिष्टं वर्तते तादृशनियमः अत्र सम्पद्यते। अर्थात् इदानीं यादिप्रत्यये परे धातोः एचः वान्तादेशः चेत् तर्हि तन्निमित्तस्यैव एतादृशनियमः सम्पद्यते। धातोः एचः वान्तादेशश्चेत् तन्निमित्तस्यैव इत्युक्ते यादिप्रत्ययनिमित्तस्यैव इति। तथा च अत्र धातोः अधातोः वान्तादेशः चेत् तन्निमित्तस्यैव इति नास्ति नियमः, यस्य कस्यापि भवति। अतः तत्र बाब्रव्य इत्यत्र वान्तादेशः आगत्य बाब्रव्य इति बभ्रो इत्यत्र वान्तादेशः आगत्य भाब्रव्य इति रूपं सिद्ध्यति इत्यभिप्रायः। एवं अस्य सूत्रस्य व्याख्यानं सम्पन्नं वर्तते। अनन्तरं क्षय्यजय्यौ शक्यार्थे इति सूत्रम् आरभ्यते। तत्रापि विशेषः नास्ति, परन्तु तत्सूत्रं श्वः वा परश्वः पश्यामः। परन्तु भवत्कृते परीक्षार्थं एतत् सूत्रपर्यन्तं धातोस्तन्निमित्तस्यैव इति अत्सन्धेः आरम्भतः अत्सन्धिप्रकरणस्य आरम्भात् एतत् सूत्रपर्यन्तं धातोस्तन्निमित्तस्यैव इति सूत्रपर्यन्तं भवति। एवं भवतु। अद्यालम् व्यासाय भवनाशाय श्रीशाय गुणराशये हृदयाय शुद्धविद्याय मध्वाय च नमो नमः। नमस्वाध्याय शुश्रूषा कृष्णपूजा